ॐ त्र्यम्बकं यजामह इत्याह मृत्योर्मोक्षे जमामृतादिति पावयेतदाह उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यथा जनय्यते वसङ्करोति तादृगेव तत् एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यात्रम्बकैश्चरन्ति आदित्यञ्चरम् पुनरेत्यनिर्वपते यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति तस्माद्वाजपेययाजी पूतो मेध्यो दक्षिण्यः प्राङ्रुद्रपति सोमग्रहैः अमुमेव तैर्लोकमभिजयते प्रत्यङ्सुराग् तेन सूयते वाज्रसृद्धः सुरान् ग्रहान् हरन्ति अनृतेनैव विषगुंसगुं सृजति हिरण्यपात्रम् मधोः पूर्णम् दधाति मधव्योऽसानीति एकधा ब्रह्मण उपहरति एकथैव यजमान आजुस्तेजो दधाति ऐन्द्राग्नमुपसादितम् सर्वाभ्यो वा एकलो वैधेनुन्तीर्थे तर्पयते एवमग्निहोत्रम् यजमानम् तर्पयते तृप्यते प्रजया पशुभिः प्रसुवर्गल्लोकम् जानाति पश्यति पुत्रम् पश्यति पौत्रम् प्रजया पशुभिर्मिथुनैर्जायते यस्यैवम् विदुषोऽग्निहोत्रम् जुह्वते य उतेन देवम् वेद विराजमेव तैराप्त्वा यजमानो वरुन्धे एकारोनेवावरुन्धे वैश्वदेवो वा अश्वः नानादेवत्याः पशवो भवन्ति अश्वस्य सर्वत्वायाम् नानारूपा भवन्ति तस्मान्नानारूपाः